श्रीरामदूताय हनुमते नमः। ॐ पंचमुखाय हनुमते रुद्रात्मकाय हुं फट्। ॐ श्री गुरुभ्यो नमः। ॐ श्री गणेशाय नमः। ॐ श्री रामचंद्राय नमः। ॐ हनुमते नमः। पवन सुतो वीरः रामदूतः कृपाकरः। पंचवक्त्रो महातेजा भक्तरक्षापरायणः। अंजनागर्भसम्भूतः केसरी नन्दनो बलवान्। रामकार्ये सदा युक्तः भवभयहरो हनुमान्। पूर्वे वानरवक्त्रं तु सूर्यकोटि सम्प्रभम्। दक्षिणे नरसिंहाख्यं भयदावानलापहम्। पश्चिमे गरुडं दिव्यं सर्वनागविनाशनम्। उत्तरे वराहवक्त्रं भूमिभारविमोचनम्। पूर्वे हयग्रीवमुखम् ज्ञानविज्ञानदायकम्। एते पंचमुखा दिव्या हनुमन्तं नमाम्यहम्। ॐ पंचमुख महावीर सर्वरक्षाकर प्रभो। देहि मे धैर्यमारोग्यं भक्तिं रामपदे स्थिराम्। वानरानन पूर्वस्तः मम शत्रून् विनाशय। नरसिंह दक्षिणे नित्यं सर्वभयात् प्ररक्षतु। गरुडो पश्चिमे पातु विषव्याधिविनाशकः। वराहोत्तरतो रक्षेत् संकटानि विनाशयेत्। हयग्रीवोर्ध्वदेशस्थः विद्यां बुद्धिं प्रयच्छतु। पंचवक्त्रो हनुमान् देवः सर्वाङ्गं मे सदावतु। नमामि पंचवक्त्रं तं दिव्यतेजो विभूषितं। रामभक्तं महावीरं सर्वसिद्धिप्रदायकम्। अञ्जनीनन्दनं देवं वायुपुत्रं दयानिधिं। सुग्रीवसचिवं वीरं राक्षसान्तकरं भजे। लङ्कादाहकरं शूरम् अक्षयस्य विनाशकम्। सीताशोकविनाशार्थं रामदूतं नमाम्यहम्। भक्तानां दुःखहर्तारं सङ्कटार्णवतारकम्। शरणागतवत्सलं देवं हनुमन्तं नमाम्यहम्। पूर्वतः पातु मां वीरः पञ्चास्य कपिनायकः। दक्षिणे नरसिंहश्च सर्वभूतभयापहः। पश्चिमे गरुडो देवः सर्वविषविनाशनः। उत्तरे वराहदेवः सर्वसौख्यप्रदायकः। ऊर्ध्वे हयग्रीवमुख ज्ञानदीपप्रकाशकः। अधस्तात् पवनसूनुः सर्वविघ्न विनाशकः। शिरो मे राघवदूतः ललाटं मारुतात्मजः। नेत्रे मे पिङ्गलाक्षश्च कर्णौ पातु महाबलः। नासिकां पातु हर्षाङ्गः। मुखं पातु कपीश्वरः। कण्ठं मे रामभक्तश्च हृदयं भक्तवत्सलः।
गतिं श्रीरामचरणाम्बुजे अचलां निष्कलङ्कां च भवसागरतारिणी बलं बुद्धिं यशोधैर्यं निरुधयत्वमरोगतां देहि मे मारुते नित्यं त्वत्पादाम्भोजसेवयां रामनामरसासक्तं मम चित्तं सदास्तु वै त्वत्कृपया महावीरं भवबन्धात् विमोचय पञ्चास्यं परमं दिव्यं भक्तानुग्रहकारकं सर्वसङ्कटनाशाय हनुमन्तं नमाम्यहम् रामदूतं महावीरम् अञ्जनीगर्भसम्भवम् अमितबलसम्पन्नं सर्वरक्षाकरं भजे नमो वायुसुतायैव नमो रामस्य सेविने नमो भक्तार्तिहन्ते च नमो दुष्टविनाशिने कपीन्द्राय नमस्तुभ्यं सुग्रीवप्रियकारिणे लक्ष्मण प्राणदात्रे च सीताशोकविनाशिने दुःखदारिद्र्यरोगादि नाशयाशु कृपानिधे शत्रुबाधां भयं घोरं हर मे पवनात्मज ग्रहपीडां महाव्याधिं दुष्टशक्तिं च दारुणा पञ्चमुख प्रसादेन नाशयाशु दयानिधे श्रीरामदूताय हनुमते नमः। ॐ पंचमुखाय हनुमते रुद्रात्मकाय हुं फट्। श्री गुरुभ्यो नमः। ॐ श्री गणेशाय नमः। ॐ श्री रामचन्द्राय नमः। ॐ हनुमते नमः। जयति पवनसुतो वीरः रामदूतः कृपाकरः पञ्चवक्त्रो महातेजा भक्तरक्षापरायणः अञ्जनागर्भसम्भूतः केसरी नन्दनो बलवान् रामकार्ये सदा युक्तः भवभयहरो हनुमान्। पूर्वे वानरवक्त्रं तु सूर्यकोटिसम्प्रभं दक्षिणे नरसिंहाख्यं भयदावानलापहम् पश्चिमे गरुडं दिव्यं सर्वनागविनाशनम् उत्तरे वराहवक्त्रं भूमिभारविमोचनम् ऊर्ध्वे हयग्रीवमुखं ज्ञानविज्ञानदायकम् एते पञ्चमुखा दिव्या हनुमन्तं नमाम्यहम्। ॐ पञ्चमुख महावीर सर्वरक्षाकर प्रभ देहि मे धैर्यमारोग्यं भक्तिं रामपदे स्थिराम्। वानरानन पूर्वस्थः मम शत्रून् विनाशय नरसिंह दक्षिणे नित्यं सर्वभयात् प्ररक्षतु। गरुडो पश्चिमे पातु विषव्याधिविनाशकः वराहोत्तरतो रक्षेत् संकटानि विनाशयेत्। हयग्रीवोर्ध्वदेशस्थः विद्यां बुद्धिं प्रयच्छतु। पञ्चवक्त्रो हनुमान् देवः सर्वाङ्गं मे सदावतु। नमामि
पञ्चवक्त्रं तं दिव्यतेजो विभूषितं रामभक्तं महावीरं सर्वसिद्धिप्रदायकम् अञ्जनीनन्दनं देवं वायुपुत्रं दयानिधिं सुग्रीवसचिवं वीरं राक्षसान्तकरं भजे लङ्कादाहकरं शूरम् अक्षयस्य विनाशकम् सीताशोकविनाशार्थं रामदूतं नमाम्यहम् भक्तानां दुःखहर्तारं सङ्कटार्णवतारकं शरणागतवत्सलं देवं हनुमन्तं नमाम्यहम् पूर्वतः पातु मां वीरः पञ्चास्य कपिनायकः दक्षिणे नरसिंहश्च सर्वभूतभयापहः पश्चिमे गरुडो देवः सर्वविषविनाशनः उत्तरे वराहदेवः सर्वसौख्यप्रदायकः ऊर्ध्वे हयग्रीवमुख ज्ञानदीपप्रकाशकः अधस्तात् पवनसूनुः सर्वविघ्न विनाशकः शिरो मे राघवदूतः ललाटं मारुतात्मजः नेत्रे मे पिङ्गलाक्षश्च कर्णौ पातु महाबलः नासिकां पातु हज्जाङ्गः मुखं पातु कपीश्वरः कण्ठं मे रामभक्तश्च हृदयं भक्तवत्सलः देहि मे हनुमन् भक्तिं श्रीरामचरणाम्बुजे अचलां निष्कलं कां च भवसागरतारिणी बलं बुद्धिं यशोधैर्यं निरुधयत्वमरोगताम् देहि मे मारुते नित्यं त्वत्पादाम्भोजसेवया रामनामरसासक्तं मम चित्तं सदास्तु वै त्वत्कृपया महावीर भमबन्धात् विमोचय पञ्चास्यं परमं दिव्यं भक्तानुग्रहकारकं सर्वसङ्कटनाशाय हनुमन्तं नमाम्यहम् रामदूतं महावीरम् अञ्जनीगर्भसम्भवम् अमितबलसम्पन्नं सर्वरक्षाकरं भजे नमो वायुसुतायैव नमो रामस्य सेविने नमो भक्तार्तिहन्ते च नमो दुष्टविनाशिने कपीन्द्राय नमस्तुभ्यं सुग्रीवप्रियकारिणे लक्ष्मण प्राणदात्रे च सीताशोकविनाशिने दुःखदारिद्र्यरोगादीन् नाशयाशु कृपानिधे शत्रुवाधां भयं घोरं हर मे पवनात्मज ग्रहपीडां महाव्याधिं दुष्टशक्तिं च दारुणा पञ्चमुख प्रसादेन नाशयाशु दयानिधे श्रीरामदूताय हनुमते नमः ॐ पञ्चमुखाय हनुमते रुद्रात्मकाय हुं फट् श्रीगुरुभ्यो नमः ॐ श्रीगणेशाय नमः ॐ श्रीरामचन्द्राय नमः ॐ हनुमते नमः
चेति पवनसुतो वीरः रामदूतः कृपाकरः पञ्चवक्त्रो महातेजा भक्तरक्षापरायणः अञ्जनागर्भसम्भूतः केसरी नन्दनो बलवान् रामकार्ये सदा युक्तः भवभयहरो हनुमान् पूर्वे वानरवक्त्रं तु सूर्यकोटिसम्प्रभम् दक्षिणे नरसिंहाख्यं भयदावानलापहम् पश्चिमे गरुडं दिव्यं सर्वनागविनाशनम् उत्तरे वराहवक्त्रं भूमिभारविमोचनम् ऊर्ध्वे हयग्रीवमुखं ज्ञानविज्ञानदायकम् एते पञ्चमुखा दिव्या हनुमन्तं नमाम्यहम् ॐ पञ्चमुख महावीरौ सर्वरक्षाकरप्रभ देहि मे धैर्यमारोग्यं भक्तिं रामपदे स्थिराम् वानरानन पूर्वस्थः मम शत्रून् विनाशय नरसिंह दक्षिणे नित्यं सर्वभयात् प्ररक्षतु गरुडो पश्चिमे पातु विषव्याधिविनाशकः वराहोत्तरतो रक्षेत् संकटानि विनाशयेत् हयग्रीवोर्ध्वदेशस्थः विद्यां बुद्धिं प्रयच्छतु पञ्चवक्त्रो हनुमान् देवः सर्वाङ्गं मे सदावतु नमामि पञ्चवक्त्रं तं दिव्यतेजो विभूषितं रामभक्तं महावीरं सर्वसिद्धिप्रदायकम् अञ्जनीनन्दनं देवं वायुपुत्रं दयानिधिं सुग्रीवसचिवं वीरं राक्षसान्तकरं भजे लङ्कादाहकरं शूरम् अक्षयस्य विनाशकम् सीताशोकविनाशार्थं रामदूतं नमाम्यहम् भक्तानां दुःखहर्तारं सङ्कटार्णवतारकं शरणागतवत्सलं देवं हनुमन्तं नमाम्यहम् पूर्वतः पातु मां वीरः पञ्चास्य कपिनायकः दक्षिणे नरसिंहश्च सर्वभूतभयापहः पश्चिमे गरुडो देवः सर्वविषविनाशनः उत्तरे वराहदेवः सर्वसौख्यप्रदायकः ऊर्ध्वे हयग्रीवमुख ज्ञानदीपप्रकाशकः अधस्तात् पवनसूनुः सर्वविघ्न विनाशकः शिरो मे राघवदूतः ललाटं मारुतात्मजः नेत्रे मे पिङ्गलाक्षश्च कर्णौ पातु महाबलः नासिकां पातु हच्चाङ्गः मुखं पातु कपीश्वरः कण्ठं मे रामभक्तश्च हृदयं भक्तवत्सलः देहि मे हनुमन् भक्तिं श्रीरामचरणाम्बुजे अचलां निष्कलं कां च भवसागरतारिणी बलं बुद्धिं यशो धैर्यं निरुधयत्वमरोगताम् देहि मे मारुते नित्यं त्वत्पादाम्भोजसेवया रामनामरसासक्तं मम चित्तं सदास्तु वै त्वत्कृपया महावीर भमबन्धात् विमोचय पञ्चास्यं परमं दिव्यं भक्तानुग्रहकारकं सर्व
सर्वसङ्कटनाशाय हनुमन्तं नमाम्यहम् रामदूतं महावीरम् अञ्जनीगर्भसम्भवम् अमितबलसम्पन्नं सर्वरक्षाकरं भजे नमो वायुसुतायैव नमो रामस्य सेविने नमो भक्तार्तिहन्ते च नमो दुष्टविनाशिने कपीन्द्राय नमस्तुभ्यं सुग्रीवप्रियकारिणे लक्ष्मण प्राणदात्रे च सीताशोकविनाशिने दुःखदारिद्र्यरोगादीन् नाशयाशु कृपानिधे शत्रुबाधां भयं घोरं हर मे पवनात्मजं ग्रहपीडां महाव्याधिं दुष्टशक्तिं च दारुणा पञ्चमुखप्रसादेन नाशयाशु दयानिधे विद्